जातिः इत्यनेन क्षत्रियत्वं स्वीक्रियते। क्षत्रियत्वरूप जाति विशिष्टः यः यद्धर्मावच्छिन्नः यद्धर्मपदेन प्रकृते नरत्वरूपधर्मः स्वीक्रियते। तथा च क्षत्रियत्वावच्छिन्नः यः नरत्वविशिष्टः सः क्षत्रियः। तादृशस्य क्षत्रियस्य क्षत्रियत्वशून्य नरत्वावच्छिन्न ब्राह्मणादिव्यावृत्तत्वविशिष्टं यद्विधेयं प्रकृते शूरः तादृशशूरः अभेदसम्बन्धेन विधीयते। नराणां क्षत्रियः शूरः इत्यस्मात् वाक्याच्च तादृशः बोधः भवति इत्यतः तत्र तद्धर्मवाचकात् नरत्वावच्छिन्नवाचकात् नरपदात् वस्तुतः नरपदेन नरत्वावच्छिन्नम् उच्यते इत्यतः तद्धर्मावच्छिन्नवाचकात् नरपदात् षष्ठी सप्तम्यौ स्तः। तथा च नराणां क्षत्रियः शूरः नरेषु वा इत्येतादृशः बोधः भवति इति उक्तम्। अत्र उद्देश्यं किम् इति चेत् जात्यादिविशेषणविशिष्टयद्धर्मावच्छिन्नः उद्देश्यः। विधेयं किम् इति चेत् शूरः विधेयः। विधेयतावच्छेदकं किम् इति चेत् जात्यादिविशेषणशून्य तद्धर्मावच्छिन्नव्यावृत्तत्वं विधेयतावच्छेदकम् इति स्थितिः एतावत्। तत्र उद्देश्ये यदि यद्धर्मव्यावृत्तत्वं विधेयतावच्छेदकं विधेयं शूरः एव विधेयः। व्यावृत्तत्वविशिष्टः शूरः शूरः व्यावृतः शूरः व्यावृत्तत्वं विधेयतावच्छेदकम् इति स्थितिः। तत्र उद्देश्ये यद्धर्मावच्छिन्नत्वं निविष्टं। यदि यद्धर्मावच्छिन्नत्वं न निवेश्यते तदा वस्तुतः तात्पर्यम् एवमस्ति। नरसमुदाये क्षत्रियाणां शौर्यमस्ति, नरभिन्नेषु राक्षसेष्वपि शौर्यमस्ति इति स्थितिः। यथा नरसमुदाये क्षत्रियाणां शौर्यं तद्वदेव नरभिन्ने समुदाये राक्षसानामपि शौर्यम् अभिप्रयते। तत्र तद्योतनाय नरेभ्यः राक्षसाः शूरतमाः इति प्रयोगः इष्टः। तत्रैव नराणां राक्षसाः शूरतमाः इति प्रयोगः नेष्टः। यतः नरसमुदाय अन्तर्गताः न हि राक्षसाः इति तद्व्यावृत्तिः इष्टा। प्रकृते उद्देश्यकोटौ यदि यद्धर्मावच्छिन्नत्वं न निवेश्यते तदा क्षत्रियत्वावच्छिन्नस्य क्षत्रियत्वशून्य यद्धर्मपदेन प्रकृते राक्षसत्वं स्वीक्रियते। क्षत्रियत्वशून्य राक्षसत्वावच्छिन्न राक्षसादि क्षत्रियत्वशून्य नरत्वं स्वीक्रियते। नरत्वं स्वीक्रियते। उद्देश्ये नास्ति, विधेयत्वस्य उद्देश्यकोटो नास्ति इत्यतः तत्र जातिपदेन राक्षसत्वं स्वीक्रियते। तथा च राक्षसत्वावच्छिन्नस्य राक्षसस्य राक्षसत्वशून्य नरत्वावच्छिन्न क्षत्रियादिव्यावृत्तत्वविशिष्टतया एव अभिप्रायः अस्ति। यतः क्षत्रियाणां केवलं शौर्यं, राक्षसानां तु शूरतमत्वमेव अस्ति इत्यतः क्षत्रियादिव्यावृत्तत्वविशिष्टतया एव शूरतमत्वं तत्र अभिप्रेतम् इत्यतः तत्रापि नराणां राक्षसाः शूरतमाः इति प्रयोग आपत्तिः इत्यतः उद्देश्यकोटौ यद्धर्मावच्छिन्नत्वं निवेश्यते। तथा च प्रकृते यद्धर्मः नरत्वं तथा च राक्षसत्वविशिष्टे नरत्ववैशिष्ट्यं नास्ति इत्यतः न हि राक्षसानां नराणां राक्षसाः शूरतमाः इति प्रयोग आपत्तिः। एवमेव विधेयतावच्छेदककोटौ धर्मद्वयं प्रविष्टम्। जात्यादिविशेषणशून्यत्वम् एवं यद्धर्मावच्छिन्नत्वं च। नराणां राक्षसाः शूरतमाः इत्यत्र नरापेक्षया राक्षसाः जात्यन्तरमित्येव तेषां नरजातौ तेषाम् अन्तर्भावः देवकोटापि न अन्तर्भावः। तेषां देवकोटापि न अन्तर्भावः। एवं राक्षसानां यादृशं शौर्यमस्ति तादृशं शौर्यं नराणां नास्ति, किन्तु देवानामेव स्यात्। तदपि प्रकृते तादृशतात्पर्यमपि इत्यतः एव क्षत्रियापेक्षया राक्षसानां शौर्याधिक्यम् अस्ति खलु। नरसमुदाये क्षत्रियाः अपि अन्तर्भूताः।
विधेयतावच्छेदककोटौ तद्धर्मावच्छिन्नत्वम् आगतं खलु नरत्वावच्छिन्नत्वं यथा ब्राह्मणानामस्ति तद्वदेव क्षत्रियाणामप्यस्ति पूर्ववाक्ये एव क्षत्रियाणां शौर्यम् उत्पादितम् इति आशंका स्यात् क्षत्रियाणां शौर्यं नास्ति वा इति आशंका स्यात् शौर्याधिक्यं कस्मात् इति चेत् नरापेक्ष्य यथा नरसमुदायान्तरतः भाषणं तु उदाहरणान्तरे स्यात् आगताः नाम प्रतियोगिविधया आगताः प्रतियोगिविधया आगताः अतः प्रकृते व्यावृत्तत्वं निविष्टं खलु विधेयतावच्छेदकं प्रकृतं व्यावृत्तत्वं तेषु क्षत्रियः अपि अन्तर्भूतः ब्राह्मणः तत्र न कोऽपि विशेषः इदानीं तद् योजनं किमर्थम् आवश्यकं नास्ति शूरत्वं तावत् नरसामान्यः अत्रापि शौर्यं यतः एकं समपेक्षया शूरतम एवमेव नरसमुदाये क्षत्रियाणामेव शौर्यम् अभिप्रेत इत्यतः क्षत्रियाणां एवमापादनं कर्तुं न शक्यते नरेभ्यः राक्षसाः शूराः इत्युक्ते नराणां राक्षसाः शूराः इति वक्तुं शक्यते अस्ति आपत्तिः अस्ति सम्भवति यदि समग्रहं कृतं इत्यतः क्षत्रे शूरतमाः इत्यस्ति किल अतः शूराः इति प्रतिपादनं इति एतावता आगतम् अत्रापि विधेयतावच्छेदककोटौ धर्मद्वयं निविष्टं तादृशधर्मद्वयस्य अन्वेषे नाम प्रत्येकस्य वा अन्वेषे नराणां क्षत्रियाः शूराः इत्यपि प्रयोगः न स्यात् तथा यतः जात्यादिविशेषणविशिष्टस्य यद्धर्मावच्छिन्नस्य नाम क्षत्रियत्वरूपजात्यादिविशेषणविशिष्टस्य यद्धर्मावच्छिन्नस्य नरत्वावच्छिन्नस्य क्षत्रियस्य जात्यादिविशेषशून्यत्वम् इदानीं न निविष्टं तथा च तद्धर्मावच्छिन्नः इत्येव पर्यवस्यते तथा च तद्धर्मपदेन नरत्वं स्वीक्रियते नरत्वावच्छिन्नः ब्राह्मणो क्षत्रियो नरत्वावच्छिन्नः ब्राह्मणः एवं क्षत्रियो किन्तु क्षत्रियत्वव्यावृत्तत्वविशिष्टतया क्षत्रियत्वावच्छिन्नव्यावृत्तत्वविशिष्टतया शौर्यस्य विधानं नाभिप्रेतम् इत्यतः नराणां क्षत्रियः शूरः इति प्रयोगो न स्यात् च सार्थक्यमस्ति इति एतावता सूत्रार्थः पर्यवसन्नः शूराः इत्यस्मात् कीदृशः बोधः जायते निरुक्तरीत्या क्षत्रियः क्षत्रियाः इत्येव बोधः जायते इति स्वीकार्यते तत्र तादृश बोधे विषयी भवति विषयो भवति तदनन्तरं षष्ठ्याः कः वा अर्थः यदि वा इति यदि च षष्ठ्याः यथा वा व्यावृत्तत्वमर्थः तद्वदेव क्षत्रियत्वशून्य नाम क्षत्रियत्वावच्छिन्नभेदः अप्यर्थः इति स्वीक्रियते षष्ठ्याः विधानं कस्मिन् अर्थे पूर्वं कृतम् अनुशासनया वस्तुगत्या अनुशासनस्य सूत्रस्य अर्थः एव वर्णितः एतदनन्तरमेव कोटिक्रमेण षष्ठ्याः अर्थः इति निर्णीयते प्रथमतया पूर्वपक्षः व्यावृत्तत्वमेव अर्थः यदि स्यात् तदा अभिप्रेतः शाब्दबोधः न स्यात् यदि अभिप्रेतशाब्दबोधसाधनार्थं अनुशासनस्यापि स्वीकर्तव्यं तत् साधनार्थं यदि षष्ठ्याः अर्थद्वयं कल्प्यते एकः अर्थः व्यावृत्तत्वरूपः द्वितीयस्तु उद्देश्यतावच्छेदक अवच्छिन्नप्रतियोगिताकभेदः एव तादृशभेदस्य प्रकृत्यर्थे अन्वयः स्वीक्रियते इति चेत् नराणां क्षत्रियाः शूराः इत्यत्र क्षत्रियत्वावच्छिन्नप्रतियोगिताकभेदः एवम् अध्वकेषु रथगामिनः शीघ्रतराः इत्यत्र रथगामित्वावच्छिन्नप्रतियोगिताकभेदः इत्येवं रीत्या शक्त्यानन्त्यावत्तिः उद्देश्यभेदेन तत्र षष्ठ्याः अपि अर्थः भिन्नः इति स्वीकार्यावत्तिः इत्यतः तथा वक्तुं न शक्यते तर्हि उच्यते एकः एव अर्थः भेदः इत्येव स्वीक्रियते तादृशभेदः भेदे उद्देश्यस्य प्रतियोगितानिरूपकत्वसम्बन्धेन तथा च नराणां क्षत्रियाः शूराः इत्यत्र नरपदोत्तरवृत्तिषष्ट्याः भेदः अर्थः तस्मिन् भेदे क्षत्रियाः इत्यत्र क्षत्रियपदवाच्यस्य क्षत्रियस्य प्रतियोगितानिरूपकत्वसम्बन्धेन अन्वयः तादृशभेदस्य च प्रकृत्यर्थे आश्रयतासम्बन्धेन अन्वयः
एवमेव षष्ठ्याः व्यावृत्तत्वोऽप्यर्थः इति स्वीक्रियते। तथा च क्षत्रियभिन्न नरव्यावृत्तत्वं शूरे आयाति इति एतावदेव सम्भवे किमर्थं वा निरुक्तरीत्या प्रयासः इति स्वीक्रियते। तथा सति नियमभङ्गापत्तिः संख्यातिरिक्तप्रत्ययार्थस्य प्रकृत्यर्थविशेष्यतया एव अन्वयः इति नियमः। तदर्थस्तु संख्यातिरिक्तः यः विभक्त्यर्थः तस्य प्रकृत्यर्थनिष्ठप्रकारकानिरूपितविशेष्यतासम्बन्धेनैव अन्वयः, न तु स्वनिष्ठप्रकारकानिरूपितविशेष्यतासम्बन्धेन। नाम संख्यातिरिक्तः विभक्त्यर्थः प्रकारतया नान्वेति इत्यर्थः लभ्यते। प्रकृते तु तत्र विभक्त्यर्थः भेदः, भेदस्य तु पुनः नरार्थे आश्रयतासम्बन्धेन अन्वयः उक्तः इति तत्र दोषापत्तिः। एवम् अत्र कथञ्चित् परिष्कारसम्भवेपि, अग्रे उच्यते परिष्कारः, अतः कथञ्चित् परिष्कारसम्भवेपि नराणां क्षत्रियेष्वेव शौर्यम् इत्यपि अस्ति प्रयोगः। इत्यपि प्रयोगः अस्ति। तत्र आश्रयत्वसम्बन्धेन नरेशन्वयः अहं वेदान्तशास्त्रे किञ्चित् उच्यते। श्रीगुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्य कृतौ वन्दे भगवन्तौ पुनः पुनः। श्रीमच्छारीरकमीमांसायाम् अध्यायचतुष्टयात्मिकायां प्रथमाध्यायस्य प्रथमपादस्य अष्टमम् अधिकरणम् आकाशाधिकरणम्। इदम् अधिकरणम् आकाशस्थल्लिङ्गादिति एकसूत्रात्मकम् अधिकरणं भवति। तत्र अध्यायचतुष्टये प्रथमः अध्यायः समन्वयाध्यायः, द्वितीयः अविरोधाध्यायः, तृतीयः साधनाध्यायः, चतुर्थः फलाध्यायः। तत्रापि प्रथमाध्यायस्य प्रथमपादे स्पष्टब्रह्मलिङ्गानां श्रुतिवाक्यानाम् अद्वितीये ब्रह्मणि समन्वयः क्रियते। द्वितीय तृतीय पादयोः अस्पष्टब्रह्मलिङ्गानां श्रुतिवाक्यानां ब्रह्मणि समन्वयः क्रियते। तत्रापि प्रायशः द्वितीयपादे उपास्यब्रह्मणि, तृतीयपादे ज्ञेयब्रह्मणि समन्वयः क्रियते। चतुर्थपादे केषाञ्चन श्रुतिवाक्यस्थ पदानाम् अजाव्यक्तादिपदानाम् अजापदम् अव्यक्तपदम् इत्यादीनां पदानाम् अर्थनिर्णयः क्रियते। चतुर्थपादे विषयो विषयश्चैव पूर्वपक्षस्तथोत्तरं संगतिश्चेति पंचांगं शास्त्रेधिकरणं स्मृतमिति अधिकरणं पंचांगं भवति। तत्र अस्य अधिकरणस्य विषयवाक्यं छान्दोग्यवाक्यं विषयः। अस्य लोकस्य का गतिरिति आकाश इति होवाच सर्वाणि हवा इमानि भूतानि आकाशादेव समुत्पद्यन्ते आकाशं प्रत्यस्तम्यन्ति आकाशो ह्येव एभ्यो ज्यायान् आकाशः परायणम् इत्यादि
छान्दोग्यवाक्यं विषयः। तत्र अयं सन्दर्भः भवति शालावत्यः ब्राह्मणः जैवलिं राजानं पप्रच्छ अस्य पृथ्वीलोकस्य अन्यस्य च लोकस्य का गतिः कः आश्रयः इति पृष्टवान्। तदानीं जैवलिः राजा एवं ब्रूते आकाश आकाशः आश्रयः गतिः इति उवाच। सर्वाणि हवा इमानि भूतानि आकाशादेव समुत्पद्यन्ते एवं आकाशं प्रत्यस्तम्यन्ति आकाशे लयः भवति आकाशो ह्येव येभ्यः लोकेभ्यः ज्यायान् एवं आकाशः परायणं परमकारणम् इति सामान्यतः श्रुतिवाक्यस्य अर्थः। पूर्वाधिकरणेन साकम् अन्तरधिकरणेन साकम् अस्य अधिकरणस्य प्रत्युदाहरणसङ्गतिः। पूर्वाधिकरणे केषाञ्चन रूपवत्पादिलिङ्गानां प्रबलैः सर्व आत्मापगमादिलिङ्गैः बाधः उक्तः। तत्र लिङ्गात् लिङ्गस्य बाधः उक्तः। अत्र अस्मिन् अधिकरणे लिङ्गात् श्रुतेः बाधः आकाशपदश्रुतेः बाधः उच्यते इति पूर्वाधिकरणेन साकम् अन्तरधिकरणेन साकम् अस्य अधिकरणस्य प्रत्युदाहरणसङ्गतिः। यद्यपि तत्रापि लिङ्गादेव अर्थनिर्णयः क्रियते अस्मिन्नपि अधिकरणे लिङ्गादेव अर्थनिर्णयः क्रियते। पुनरुक्तिः न भवति वा इत्युक्तौ अयं विशेषः अनयोः अधिकरणयोः अत्र लिङ्गात् श्रुतिबाधार्थम् एकः न्यायः अधिकः अस्मिन् अधिकरणे त्यजेदेकं कुलस्यार्थे इति एकः न्यायः अधिकः। अतः पूर्वाधिकरणेन साकम् अस्य अधिकरणस्य पौनरुक्त्यं न भवति। एवं श्रुतिसङ्गतिः भवति। अनया श्रुत्या अद्वितीये ब्रह्मणि सर्वाणि हवा इमानि भूतानि इति श्रुत्या अद्वितीये ब्रह्मणि समन्वयः क्रियते। श्रुतिसङ्गतिः अस्ति एवं अधिकरणसङ्गतिः अस्ति एवं पादसङ्गतिः अस्ति। स्पष्टब्रह्मलिङ्गकम् इदं वाक्यं ब्रह्मणि समन्वितं भवति इति कृत्वा पादसङ्गतिः अस्ति। एवं अध्यायसङ्गतिः अस्ति। एवं अद्वितीये ब्रह्मणि समन्वयः क्रियते इति अध्यायसङ्गतिः अस्ति। एवं शास्त्रसङ्गतिरपि अस्ति। पूर्वस्मिन्नधिकरणे लिङ्गात्तु लिङ्गस्य बाधः इत्युक्तम्। अस्मिन्नधिकरणे तु लिङ्गात् श्रुतेः बाधः। एषा सङ्गतिः प्रत्युदाहरणसङ्गतिः उभयोपि एकं भवति। प्रतिदाहरणसम्बन्धे कथं भवति? कुतः? कुतः तत्र लिङ्गात् लिङ्गस्य बाधः अत्र तु लिङ्गात् श्रुतेः बाधः। एवं तत्र लिङ्गात् लिङ्गस्य बाधः उक्तः। अत्र लिङ्गात् लिङ्गस्य बाधः नोच्यते। तत्र लिङ्गस्य बाधः अत्र श्रुतेः बाधः। अत्र पूर्वाधिकरणे
लिङ्गेन लिङ्गस्य बाधकत्वा सिद्धान्तः कृतः अत्र अधिकरणे पूर्वपक्षः अत्र लिङ्गेन लिङ्गस्य बाधः भवति चेत् भवतु नाम परन्तु लिङ्गेन श्रुतेर्बाधः कथमपि भवितुं नार्हति इति लिङ्गस्य प्रामाण्यमस्ति किल किम्? अत्र लिङ्गम् अत्र श्रुत्या बाधः क्रियते पूर्वस्तु तु श्रुत्या बाधः न, श्रुतेः बाधः। श्रुतेः भवतु श्रुतेः बाधः क्रियते श्रुतेः लिङ्गेन एवं बाधः तत्र एवं नोक्तं किल तत्र तस्मिन् अधिकरणे एवं नोक्तं किल श्रुतेः बाधः तत्र नोक्तं किल लिङ्गादर्थनिर्णयः उभयकर्तव्यः भोः लिङ्गादर्थनिर्णयः उभयकर्तव्यः तत्र लिङ्गात् लिङ्गस्य बाधः उच्यते अत्र लिङ्गात् श्रुतेः बाधः उच्यते अस्मिन् अधिकरणे भवद्भिः पूर्वपक्षदृष्ट्या सङ्गतिः उपवादयितुं न शक्यते वा तदपि उक्तम् एवमेव उच्यते किल उच्यते किल पूर्वपक्षे किम् उच्यते श्रुतिः प्रबला इत्युच्यते श्रुतिः प्रबला इत्युच्यते लिङ्गापेक्षया श्रुतिः प्रबला किल अतः आकाशपदश्रुत्या आकाशः इत्युक्तौ भूताकाशमेव स्यात् लिङ्गात् श्रुतिः प्रबलस्य भवतु तत्र लिङ्गात् लिङ्गस्य बाधः इत्यपि उक्तः अत्र लिङ्गात् श्रुतेः प्राबल्यात् भूताकाशमेव भवतु श्रुतेर्बाधः वक्तुं न शक्यते इति श्रुतिः प्रबला भवतु इति पूर्वपक्षेण इदानीं ब्रह्मदृष्ट्या तदपि सिद्धान्तरीत्या श्रुतेः बाधः उच्यते तत्र लिङ्गात् लिङ्गस्य बाधः तत्र लिङ्गात् श्रुतेः बाधः सिद्धान्ते एवं भवति अत्र अयं संशयः अत्र अस्मिन् श्रुतिवाक्ये सर्वाणि हवा इमानि भूतानि आकाशान्तम् असलोकस्य कालकृते आकाश इति होवाच अत्र आकाशपदेन किं गृह्यते भूताकाशं वा उत परमात्मा वा इति संशयः संशयस्य किं बीजम् इत्युक्तौ आकाशपदं भूताकाशे सुप्रसिद्धं भवति लोके वेदे च एवं यत्र वाक्यशेषवशात् असाधारणगुणश्रवणात् वा यत्र ब्रह्म निर्धारितं भवति तत्र ब्रह्मण्यपि आकाशमुक्तः प्रयुज्यमानः वर्तते उदाहरणतया तत्र श्रुतिवाक्यद्वयं तत्र दत्तं भाष्ये किं दत्तं प्रथम उदाहरणं किमस्ति यदेष आकाश आनन्दो न स्यात् इति प्रथमश्रुतिवाक्यं द्वितीयं वाक्यं किमस्ति आकाशो वै नामरूपयो निर्वहिता तेजदन्तरा तद्ब्रह्म तत्र कथम् आरब्धं तत्र वाक्यशेषवशात् इति असाधारणगुणश्रवणात् वा इति तत्र असाधारणगुणश्रवणात् इति द्वितीयस्य इदानीं प्रथम उदाहरणं